पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दर्शोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः
अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामेत्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थाणाम्
उपनयसि सम्भेदमनघम्